उदराशोषग्रापिकरो भवन्ति मान मदियारिनिधिकरायुर्वन्तो अदितिरोरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमादितिर्जानितभगमा गौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव यतो यतः समीयते ततो नु अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः दुष्मानि देव सवितुर्दुरितानि पराशुव जतिर्वन्तं न आशुव ओम शान्ति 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु